वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां भवतां समेषां हार्दं स्वागतं व्याहरामि। अहं बी वेंकटरमण इत्यभिधः कर्नाटकसंस्कृतविश्वविद्यालये बेङ्गलूरुनगरे सहाचार्यपदम् अलङ्कुर्वाणः अस्मि। अद्य भवतः सर्वान् कौण्डभट्टप्रणीते वैयाकरणभूषणसाराख्ये ग्रन्थे विद्यमानं यत् लकारार्थनिर्णयाख्यं प्रकरणं तत्र लडर्थं लिडर्थं च अधिकृत्य किञ्चित् बोधयामि। अद्यतनस्य पाठस्य मुख्यांशाः एते वर्तन्ते। उपोद्घातः, पाठस्यास्य उद्देश्यं, दशानां लकाराणां विभागः, वर्तमानकालस्वरूपं, नित्येषु वस्तुषु लट्प्रयोगानुपपत्तिशङ्का तत्समाधानञ्च, अत्रैव विषये वाक्यपदीयसंवादः। एतावता लडर्थनिर्णयान्तर्गताः मुख्यांशाः समाप्ताः। लिडर्थान्तर्गततया त्रयः मुख्यांशाः वर्तन्ते। लिडर्थनिरूपणं, परोक्षे लिटिति सूत्रे परोक्षपदसार्थक्यम्, एवं उदयनाचार्याणां यः प्रयोगो वर्तते व्यातेने किरणावलीम् उदयनः इति, स च प्रयोगः संगतो वा असंगतो वा इति विचारः। अंततो गत्वा एतेषां समेषाम् अंशानां सारः इति आहत्य अद्यतनस्य पाठस्य एते मुख्यांशाः भवन्ति। तत्र एकैकम् अंशम् अधिकृत्य इदानीं पाठयामि। उपोद्घाते अंशे छात्राः को नाम धात्वर्थः, तत्र नैयायिकाः मीमांसकाश्च कथं विप्रतिपन्नाः वर्तन्ते, धातुवाच्या भावना उत आख्यातवाच्या भावना, भावनायाः प्रत्ययवाच्यत्वे धात्ववाच्यत्वे च को दोषः इत्यादिकं धात्वर्थनिर्णयाख्यप्रकरणमधिकृत्य प्रवृत्तेषु विगतेषु पाठेषु विस्तरेण छात्राः अजानन् एव। तत्रैव प्रसंगे फलव्यापारयोर्धातुः आश्रयेतु तिङस्मृताः, फले प्रधानं व्यापारः तिङर्थस्तु विशेषणम् इति कारिका व्याख्यावसरे आख्यातस्य अर्थात् लकारस्य लःकर्मणि च भावे चाकर्मकेभ्यः इति सूत्रबलात् कर्मणि कर्तरि च शक्तिरभ्युपगन्तव्या, न तु दर्शनान्तरेषूक्तरीत्या कृतौ वा भावनायां वा व्यापारे वा इति सयुक्तिकं ग्रन्थकृता प्रदर्शितमस्ति। तत् छात्राः सम्यक् अवागच्छंश्च। किन्तु तत्र प्रकरणे लकारसामान्यस्य अर्थात् दशानामपि लकाराणां कुत्र शक्तिरिति मात्रं निरूपितमस्ति। यथा इदानीमेव उल्लिखिते श्लोके फलव्यापारयोर्धातुराश्रयेतु तिङस्मृताः, आश्रयेतु तिङः, तिङः नाम लकारस्य आदेशभूताः तिङः तत्र उपाप्ताः, ते आश्रये अर्थात् फलाश्रये कर्मणि, व्यापाराश्रये कर्तरि च स्मृताः इति कारिकायां प्रतिपादितम्। अयमेव अंशः विस्तरेण भूषणसारे कौण्डभट्टेनापि निरूपितः। तस्मात् तत्र प्रकरणे लकारसामान्यस्य अर्थात् दशानामपि लकाराणां, लट्लकारस्य वा भवतु, लिट्लकारस्य वा भवतु, लुट्लकारस्य वा भवतु, सर्वस्यापि लकारस्य कुत्र शक्तिः इति चेत् कर्तरि कर्मणि च शक्तिः इति मात्रं तत्र निरूपितमस्ति।
किन्तु कर्ता कर्म च अर्थः सर्वस्यापि लकारस्य लकारसामान्यस्य सामान्यभूतोऽयम् अर्थः लकारविशेषस्य अर्थात् लट्लकारस्य लिट्लकारस्य लुट्लकारस्य तत्तल्लकारस्य कुत्रापि शक्तिरस्ति वा अर्थात् कर्तृकर्मरूप अर्थस्तु सिद्ध एव तत्तु सामान्यः अर्थः सर्वेषां समानोऽयमर्थः तदतिरिच्य विशेषतः अस्य लकारस्य कोऽप्यर्थोऽस्ति वा लिट्लकारस्य कोऽप्यर्थोऽस्ति वा विशेषतया नाम कर्तृसामान्यरूप अर्थापेक्षया अधिकः कश्चन अर्थोऽस्ति वा न वा इत्यादिकं लकारार्थनिर्णये प्रकरणे ग्रन्थकृता तत्र निरूपितमस्ति। तस्मात् तस्मिन् प्रकरणे विद्यमानान् अंशान् आदाय लडर्थनिर्णयः लिडर्थनिर्णयः इति मुख्य अंशद्वयम् अद्यतनं पाठे छात्राः जानन्ति। पाठस्यास्य उद्देश्यम् एवं वर्तते। पाठस्यास्य उद्देश्यं किं वा स्यात् इति छात्राः स्वयमेव ज्ञातुं शक्नुवन्ति। यतोहि उपोद्घाते एव समये मया प्रतिज्ञातं लडर्थः लिडर्थश्च अद्यतने पाठे अहं पाठयामीति। तावता छात्राः जानन्ति यत् अस्य पाठस्य मुख्यम् उद्देश्यं वर्तते लडर्थनिरूपणं लिडर्थनिरूपणमिति। नित्येषु वस्तुषु कथं लट्लकारप्रयोगः सङ्गच्छते, लटा लकारेण वर्तमानकालोऽयं किं वाच्यो वा उत द्योत्यो वा इत्यादिकमपि अस्मिन् पाठे बोध्यते। तत्सर्वविषयकज्ञानं प्रदानमपि अस्य पाठस्य मुख्यमुद्देश्यं भवति। तर्हि प्रथमं लटः कः अर्थः विशेषार्थः, लिटः कः विशेषार्थः इति ज्ञानात् प्राक् प्रथमतः कति लकाराः वर्तन्ते इति लकाराणां विभागं पश्यामः। तत्र 10 लकाराः वर्तन्ते। तेषां समेषां कर्तृकर्मणि अर्थः इति धात्वर्थप्रकरणमधीतवतां भवतां छात्राणां समेषां सुविदितमेव। तान् 10 लकारान् बोधसौकर्याय ग्रन्थकर्ता कौण्डभट्टः तावत् द्विधा विभज्य निरूपयति यत् टितः ङितश्च द्विधा लकाराः वर्तन्ते इति। टितः नाम यत्र टकारः इत्संज्ञको भवति सः लकारः टित् लकारः इत्यभिधीयते। ङित् नाम यत्र लकारे ङकारः इत्संज्ञको भवति सः लकारः ङिद् लकारः इत्यभिधीयते। एवञ्च टितः ङितश्चेति द्विधा लकाराः वर्तन्ते। तत्र लट् लिट् लुट् रुट् लेट् लोट् इति 6 टितः लकाराः वर्तन्ते। छात्राः जागरूकतया पश्यन्तु। इदानीम् उक्ताः ये लकाराः ते सर्वेपि टितः अर्थात् तेषु सर्वेष्वपि लकारेषु टकारः इत्संज्ञकः वर्तते। तस्मात् एते लकाराः टितः इत्यभिधीयन्ते। एवं ङितः 4 लकाराः वर्तन्ते। लङ् लिङ् लुङ् लृङ् इति 4 ङितो लकारो वर्तन्ते इति विभागः। एवञ्च 6 टित् लकाराः 4 ङित् लकारश्चेति आहत्य 10 लकाराः सम्पन्नाः। टितां लकाराणाम् अर्थं तु ग्रन्थकृता अनया कारिकया संगृह्णाति यत् वर्तमाने परोक्षे शोभाविन्यर्थे भविष्यति विद्यादौ प्रेरणादौ च क्रमाज्ञेया लडादयः इति। लडादयः अर्थात् लट् लिट् लुट् रुट् लेट् लोट्
इति षट् लकाराः लडादयः इति शब्देन विवक्षिताः। ते लडादयः क्रमात् क्रमशः वर्तमाने इति प्रभृति ये अर्थाः उक्ताः श्लोके तेष्वर्थेषु विज्ञेयाः इति श्लोकस्य अन्वयक्रमः। पुनरेकवारं स्पष्टीकरिष्यामि। लडादयः अर्थात् लट् प्रभृति लोट् पर्यन्तं ये टितो लकाराः वर्तन्ते ते क्रमात् क्रमशः वर्तमाने परोक्षे इत्यादिषु अर्थविशेषेषु ज्ञेयाः बोध्याः इति कारिकाया अर्थः। एवञ्च अनया कारिकया नाम वर्तमाने परोक्षे शोभाविन्यर्थे भविष्यति विद्यादौ प्रेरणादौ च क्रमाज्ञेया लडादयः इति कारिकया लट्लकारस्य वर्तमानार्थे शक्तिः, लिट्लकारस्य परोक्षे शक्तिः, लुट्लकारस्य शोभाविनि शक्तिः, लृट्लकारस्य भविष्यति शक्तिः, लेट् लोट् लकारयोस्तु विद्यादिषु प्रेरणादिषु च शक्तिरिति ज्ञायते। लट्लकारस्य वर्तमाने शक्तिः इति अनया कारिकया ग्रन्थकृता संगृहीतम् इति इदानीं भवता ज्ञातं स्यात्। किन्तु किं वयं ग्रन्थकृता कौण्डभट्टेन उक्तं सर्वम् अङ्गीकुर्मः? यदि ग्रन्थकृता तथा उक्तं चेत् तत्र किं प्रमाणम् इति वस्तुतः प्रमाणस्य अन्वेषणं कर्तव्यम्। एवं वर्तमाने लट् इति कारिकया ग्रन्थकृता बोधितं चेत् कोऽयं वर्तमानो नाम वर्तमानस्वरूपं किम् इत्यादिकमपि अवश्यं ज्ञातव्यं भवति। तस्मात् इदानीम् अग्रिमे बिन्दौ वर्तमानो नाम कः इति वर्तमानकालस्वरूपम् एवं वर्तमाने लट् इति ग्रन्थकृता उक्ते किमपि सूत्रकृतं प्रमाणमस्ति वा इत्येतान् अंशान् वयं पश्यामः। अग्रिमांशः अयं वर्तते वर्तमानस्वरूपमिति। यथा मया उक्तं कारिकायां तावत् ग्रन्थकर्ता कौण्डभट्टः वर्तमाने परोक्षे शोभाविन्यर्थे भविष्यति इत्यादि रीत्या वर्तमाने लट् अर्थात् लट् लकारस्य वर्तमानः अर्थः इति प्रतिज्ञातम्। कोऽयं वर्तमानो नाम तत्र किं प्रमाणम् इत्यादि जिज्ञासायां वयम् एवं कथयामः। वर्तमानकालः लटः अर्थः। अत्र किं प्रमाणम् इति चेत् न हि ग्रन्थकर्ता कौण्डभट्टो वा अथवा कारिकाकर्ता भट्टोजीदीक्षितो वा स्वकपोलकल्पितमर्थं ब्रवीति, किन्तु पाणिनिसूत्रम् आधारीकृत्यैव लट्लकारस्य वर्तमानः कालः अर्थः इति प्रतिजानीते। किमिदं पाणिनिसूत्रं यत् लट्लकारस्य वर्तमानार्थकत्वं प्रतिपादयति इति चेत् वर्तमाने लट् इति हि पाणिनिसूत्रं वर्तते। तस्य सूत्रस्य अयमर्थः वर्तमानकाले विद्यमाना या क्रिया तद्वाचकात् धातोः लट् इति सूत्रार्थः। एवञ्च लटो वर्तमानार्थकत्वे वर्तमाने लट् इति सूत्रमेव प्रमाणम्। तत्र कोऽयं वर्तमानकालो नाम इति चेत् द्वे लक्षणे ग्रन्थकृता प्रदर्शिते भूषणसारे ग्रन्थे। प्रारब्धापरिसमाप्तत्वम् इत्येकं लक्षणं, भूतभविष्यद्भिन्नत्वम् इत्यपरं लक्षणं। तथा हि एकम् उदाहरणं स्वीकृत्य समन्वयं कुर्मः। देवदत्तः पचति अथवा चैत्रः पचति इति वाक्ये पचति इति लट् प्रयोगः दृश्यते। तत्र लट् प्रयोगः उपपादनीयश्चेत् स च धातुः वर्तमानकाले विद्यमाना या पाकक्रिया तद्वाचको भवेत्। तदैव वर्तमाने लट् इति सूत्रेण
पचति इति लट् प्रयोगः संगच्छते। तर्हि तत्र देवदत्तः पचति इति प्रयोगस्थले या पाकक्रिया वर्तते सा किं वर्तमानकाले वर्तते वा इति कथं ज्ञातव्यम्? एतल्लक्षणं तत्र संगतं चेत् सा क्रिया वर्तमानकालिकी इति वक्तुं शक्यते। तर्हि किं नाम वर्तमानत्वं? प्रारब्धापरिसमाप्तत्वम् इत्येकं लक्षणमुक्तं। यद्येतल्लक्षणं तत्रत्य पाकक्रियायां समन्वितं स्यात् तदवश्यं सा क्रिया वर्तमानकालिकी क्रिया तद्वाचकात् धातोः पचति इति लट्लकारस्य संगच्छते इति वक्तुं शक्यते। पश्यामः उदाहरणं। पचति देवदत्तः इत्यत्र पाकक्रिया नाम चुल्युपरिधारणप्रभृति चुल्यधस्थापनपर्यन्तं या क्रिया प्रवर्तते सा क्रिया पाकक्रिया इत्यभिधीयते इति भवन्तः सर्वेपि जानन्त्येव। तदन्तराळसमये चुल्युपरिधारणप्रभृति चुल्यधस्थापनपर्यन्तं यः समयो वर्तते तदन्तराळसमये या क्रिया सा प्रारब्धा असमाप्ता च इति परिगण्यते। यतोहि पाकक्रियाया आरम्भः चुल्युपरिधारणेन भवति, चुल्यधस्थापनेन च समाप्यते। तावत्पर्यन्तं विद्यमाना या क्रिया सा प्रारभ्य असमाप्ता इव परिगण्यते। तस्मात् तदाश्रयः कालः यः अन्तराळकालः वर्तते सः वर्तमानकालः इत्युच्यते। एवञ्च तदानीं पचति इति लट्लकारः प्रयुज्यते। यदि पाकः समाप्तः तदा प्रारब्ध असमाप्तत्वं पाकक्रियाया नास्ति, अपि तु समाप्तत्वमेव वर्तते इति कृत्वा तत्समये पचति देवदत्तः इति प्रयोगः असङ्गतः स्यात्, न प्रयोज्यश्च। एवं रीत्या देवदत्तः पचति इत्यत्र प्रथमस्य लक्षणस्य समन्वयो भवति। द्वितीयं यत् लक्षणमस्ति भूतभविष्यद्भिन्नत्वं हि वर्तमानत्वम् इति, तदपि अत्र समन्वितं भवति। किन्तु अस्य लक्षणस्य समन्वयः ज्ञातव्यश्चेत् प्रथमं भूतत्वं नाम किं, भविष्यत्वं नाम किम् इति अज्ञात्वा भूतभविष्यद्भिन्नत्वरूपलक्षणं तत्र ज्ञातुमेव न शक्यते। तस्मात् किं नाम भूतत्वम् इत्युक्ते वर्तमानकालध्वंसप्रतियोगित्वं हि भूतत्वं, वर्तमानप्रागभावप्रतियोगित्वं हि भविष्यत्वम् इति तार्किकशैल्या कश्चन परिष्कारः क्रियते शास्त्रज्ञैः। सामान्यतया भूतत्वं नाम किं, भविष्यत्वं नाम किमिति सर्वेपि छात्राः, अन्ये पामराश्च पण्डिताश्च सर्वेपि जानन्त्येव। किन्तु तार्किकशैली एषा वर्तते यत् सर्वोऽपि पदार्थः निष्कृष्य निरूपणीयः। तद्वत् भूतत्वं नाम किमित्युक्ते तया शैल्या ते इत्थं परिष्कुर्वन्ति, वर्तमानकालध्वंसप्रतियोगित्वं हि भूतत्वं, वर्तमानप्रागभावप्रतियोगित्वं हि भविष्यत्वम्। एकत्र समन्वये प्रदर्शिते सति छात्राणां क्लेशो न भवति। यत् मन्यताम् अत्र कश्चन घटोऽस्ति, स च घटः ध्वस्तः। एवञ्च घटे ध्वस्ते सति अतीतोऽयं घटः इति व्यवहारः जायते, अर्थात् भूतकालिकोऽयं घटः इति। तादृशे घटे भूतकालः वर्तते, अर्थात् वर्तमानकालध्वंसप्रतियोगित्वरूपलक्षणं तत्र संगच्छेत्। पश्यामः। वर्तमानो यो ध्वंसः इत्युक्ते घटध्वंसः, घटध्वंसस्य प्रतियोगी घटः इति कृत्वा वर्तमानकालध्वंसप्रतियोगित्वरूपं भूतत्वं तस्मिन् घटे वर्तते। एवमेव अत्र यदि कश्चन घटः भाविकाले उत्पत्स्यति चेत् घटोऽत्र भविष्यति इति व्यवहारः लोके दृश्यते। तस्मात् घटस्य भविष्यत्वम् अत्र उच्यते च। यदि घटस्य भविष्यत्वम् इति वक्तव्यं चेत् तत्र वर्तमानकालप्रागभावप्रतियोगित्वं रूपं लक्षणं तत्र संगच्छते वा इति भवता द्रष्टव्यम्। पश्यामः। इदानीं घटः नास्ति, अग्रिमे क्षणे उत्पत्स्यते,
तस्मात् एतत् क्षणे घटस्य प्रागभावः वर्तते। वर्तमानः यः प्रागभावः इदानीं घटप्रागभावः, घटप्रागभावस्य प्रतियोगी घटः इति कृत्वा घटप्रागभावप्रतियोगित्वं घटे वर्तते। तस्मात् तत्र घटो भविष्यत्कालिकः इति व्यवहारश्च जायते। एवञ्च भूतत्वं नाम किं, भविष्यत्वं नाम किम् इति भवता ज्ञातं। तर्हि भूतभविष्य भिन्नः यः वर्तते सः वर्तमानकालिकः इति व्यवहारः दृश्यते। तादृश उभयघटभिन्नः यो घटो वर्तते, अर्थात् वर्तमानकालध्वंसप्रतियोगी वर्तमानकालप्रागभावप्रतियोगी च यो घटो वर्तते, तादृश उभयविधघटभिन्नः यः घटः सः घटः वर्तमानः इति व्यवहारः। एवञ्च अनया रीत्या यदा पाकक्रिया आरब्धा, अर्थात् चुल्युपरि धारणं कृतं, तस्याम् अवस्थायां पाकक्रियाया नापि ध्वंसोऽस्ति नापि प्रागभाव इति तत्प्रतियोगित्वं, ध्वंसप्रतियोगित्वं वा प्रागभावप्रतियोगित्वं वा पाकक्रियां नास्ति इति भूतभविष्यद्भिन्नत्वरूपवर्तमानकालित्वं तत्र वर्तमानकालिकत्वं तत्र वर्तते इति भवति तदा लट्प्रयोगः। एवं रीत्या लक्षणद्वयस्यापि तत्र समन्वयो द्रष्टव्यः। प्रियछात्राः, एतावता पाठेन वर्तमानस्वरूपं किमिति भवता ज्ञातं। देवदत्तः पचति इत्यादिषु प्रयोगेषु च कथं सः लट्लकारः प्रयुज्यते इति सोदाहरणं च भवता ज्ञातम्। किन्तु अत्र काचन आशंका भवेत्। आत्मा अस्ति, पर्वताः तिष्ठन्ति इति नित्यपदार्थकर्तृकक्रियायाम् एतादृशं वर्तमानत्वं कथं वा प्रदर्शयितुं शक्यते? कथं वा आत्मा अस्ति, पर्वताः तिष्ठन्ति इति लट्लकारः संगच्छते इति आशंका अवश्यं भवति। यतोहि क्रियायाः किन्नाम वर्तमानत्वम् इति पृष्टे अस्माभिः एतावता पाठेन किं निरूपितं? प्रारब्धापरिसमाप्तत्वं हि क्रियायाः वर्तमानत्वम् इति निरूपितं। तदैव लट्लकारप्रयोगोऽपि भवतीत्युक्तं। किन्तु आत्मा अस्ति, पर्वताः तिष्ठन्ति इत्यत्र आत्मनः नित्यत्वात्, पर्वतस्य च अनादित्वात्, आत्मधारणानुकूलक्रियाया अपि नित्यत्वं, पर्वतकर्तृकस्थितिक्रियाया अपि नित्यत्वम् अवश्यं ज्ञातमेव, सर्वैः अनुभूतमेव। एवं सति तदीयक्रियायाः नित्यत्वात् प्रारब्ध अपरिसमाप्तत्वं रूपलक्षणं तत्र न संगच्छते। यतोहि प्रारम्भः समाप्तिश्च अनित्यस्य वस्तुनः भवति। आत्मनो नित्यत्वात् तदीयधारणानुकूलक्रिया अपि नित्या वर्तते। पर्वतस्य अनादिकालतः वर्तमानत्वात् तदीयस्थित्यनुकूलक्रियाया अपि नित्यत्वं वर्तते। एवञ्च नित्यभूतयोः तयोः क्रिययोः नापि प्रारम्भो वर्तते नापि समाप्तिश्च वर्तते इति प्रारब्धापरिसमाप्तत्वरूपवर्तमानत्वं तत्र न संगच्छते। तर्हि कथम् आत्मा अस्ति, पर्वताः तिष्ठन्ति इति लट्लकारः स्यात् इति कश्चन आक्षेपः, छात्राणां जिज्ञासा च अवश्यं भवत्येव। आक्षेपे सति ग्रन्थकृता तावत् स च आक्षेपः इत्थं समाहितः। यद्यपि आत्मकर्तृकधारणानुकूलः यः व्यापारो वर्तते, पर्वतकर्तृकस्थित्यनुकूलव्यापारः यः वर्तते, तस्य च नित्यत्वात् प्रारब्धासमाप्तत्वरूपं वर्तमानत्वं तत्र दुरुपपादं। तथापि लट्प्रयोगस्तु उपपादयितुं शक्यते। कथं? प्रारब्धापरिसमाप्तत्वं तदीयक्रियायाः नास्ति चेत् तर्हि वर्तमानत्वं नास्तीत्येवायातं। तर्हि लट्लकारः वर्तमानत्वे सत्येव भवति। तर्हि वर्तमानत्वं तु नास्ति, लट्लकारस्तु भवति इति कथं स्ववचो व्याघातः उच्यते
इति चेत् श्रूयताम्। आत्मकर्तृकक्रियायाः प्रारब्धापरिसमाप्तत्वरूपवर्तमानत्वं तु अवश्यं नास्त्येव, किन्तु यस्मिन् काले आत्मा अस्ति इति प्रयोगः क्रियते, यस्मिन् काले पर्वतास्तिष्ठन्ति इति प्रयोगश्च क्रियते, तदा तत्कालीनराज्ञां या क्रिया प्रारब्धापरिसमाप्ता वर्तते तत् क्रियागतं वर्तमानत्वं पर्वतकर्तृकस्थितौ आरोप्य पर्वतास्तिष्ठन्ति इति प्रयोगः उपपादनीयः। एवमेव आत्मा अस्ति इति प्रयोगेऽपि शरीरविशिष्टः आत्मा आत्मशब्दवाच्यः इति स्वीकृत्य शरीरस्य या क्रिया प्रारब्धा परिसमाप्ता तदीयक्रियागतं वर्तमानत्वम् आत्मनि आरोप्य आत्मा अस्ति इति व्यवहारश्च उपपादनीयः। अस्य समाधानस्य सारः अयं वर्तते, वस्तुतः तत्र वर्तमानत्वं नास्ति चेदपि समीपस्थे पदार्थान्तरे विद्यमानं वर्तमानत्वम् अत्र आरोप्य बलादारोप्ययं व्यवहारः उपपादनीयः इति। किम् एवं यत् कुत्रापि दृष्टं वा, अन्यत्र विद्यमानं धर्मम् अन्यत्र आरोप्य अस्मदभीष्टप्रयोगसाधनम् इति रीतिः कुत्रापि दृष्टा वा इति भवतां शङ्का जायेत। किन्तु लोके अस्ति एतादृशाः प्रयोगाः। यथा उदाहरणाय एकं कथयामि। तमः इति वस्तुतः निष्क्रियं वस्तु, किन्तु लोके तमो गच्छति इति प्रयोगः सार्वजन अनुभवसिद्धः वर्तते। तमसः निष्क्रियत्वे कथं तमो गच्छति इति व्यवहारः स्यात् इति चेत् वस्तुतः तत्र गमनक्रिया तमसि नास्ति, किन्तु दीपः अपस्रियते चेत् तत्र तमो गच्छति इति व्यवहारः जायते। अर्थात् दीपापसरणक्रियायां यत् वर्तमानत्वमस्ति अथवा दीपे या क्रिया वर्तते तां क्रियां तमसि आरोप्य तमो गच्छति इति व्यवहारः सर्वजनीनोऽयम् अनुभवः। तद्वत् प्रकृतेऽपि आत्मसत्तायाः नित्यत्वेऽपि समीपस्थशरीरगताया क्रिया तद्गतं वर्तमानत्वम् आत्मसत्तायाम् आरोप्य आत्मा अस्ति इति व्यवहारश्च उपपादनीयः इति अस्य सारः वर्तते। इदानीम् उक्ते विषये वाक्यपदीयस्य संवादोऽपि दृश्यते। वाक्यपदीयकारः भर्तृहरिः स्वकीये ग्रन्थे परकीय क्रियामादाय नित्यानां पदार्थानां वर्तमानत्वादिकम् उपपादयितुं शक्यते इति निरूपितं। यथा कारिकां पश्यन्तु। परतो भिद्यते सर्वम् आत्मा तु न विकल्पते पर्वतादिस्थितिस्तस्मात् पररूपेण भिद्यते। पुनरेकवारं कथयामि। परतो भिद्यते सर्वम् आत्मा तु न विकल्पते पर्वतादिस्थितिस्तस्मात् पररूपेण भिद्यते। तस्य अयमर्थः सर्वं नित्यं वा अनित्यं वा सर्वमपि पदार्थजातं परतः पदार्थान्तर्गतक्रियावेशतः भिद्यते भूतभविष्यादिभिन्न व्यवहारविषयो भवति। आत्मा तु द्रव्यं तु न विकल्पते न विचलति स्वतः क्रियाश्रयो न भवति। तस्मात् स्वरूपेण सर्वस्याप्यर्थस्य भेदासंभवात् पर्वतादिस्थितिः आदिशब्देन घटादेरनित्यस्य संग्रहः। तेषां स्थित्यादिः पररूपेण राजदेवदत्तादिनिष्ठक्रियारूपेण भिद्यते भूतभविष्यदादि भिन्न व्यवहार विषयो भवति इति कारिकाया अर्थः। एवञ्च अस्याः कारिकातः स्पष्टं ज्ञायते यत् आत्मास्ति पर्वतास्तिष्ठन्ति इत्यादौ आत्मसत्तायाः पर्वतकर्तृकस्थितेश्च नित्यत्वेन सनातनत्वात् स्वतः वर्तमानत्वादिभेदस्य उपपादयितुमशक्यत्वेपि पदार्थान्तर्गतक्रियातः वर्तमानत्वादिकम् उपपादयितुं शक्यमिति।
प्रियछात्राः, एतावत्पर्यन्तं लट्लकारस्य वर्तमानः अर्थश्चेत् तत्र किं प्रमाणं, तत्र कोऽयं वर्तमानो नाम अयं वर्तमानकालः नित्येषु वस्तुषु कथम् उपपादयितुं शक्यते इत्यादि विचारः सर्वोऽपि भवता श्रुतः। ग्रन्थकृता मध्ये कश्चन अवान्तरः विचारः उत्थापितः यत् अस्तु सूत्रप्रमाणेन सूत्रप्राबल्यात् वर्तमानकालः लट्लकारस्य अर्थः इति स्वीकुर्मः, किन्तु किमयं वर्तमानः अर्थः लट्लकारेण वाच्यो वा उत द्योत्यो वा इति कश्चन विचारः प्रासंगिकः ग्रन्थकृता अत्र ग्रन्थे उद्भावितः। कोऽयं द्योत्यः वाच्यो नाम लट्लकारवाच्यः वर्तमानः इत्युक्ते लट् तावत् वाचको भवति, तस्य वाच्यार्थः वर्तमानकालो भवति। लट्लकारद्योत्यः इत्युक्ते लट्लकारः वर्तमानार्थस्य न वाचकः अपि तु द्योतक एव। कथम् इदानीम् अस्तु तर्हि लट्लकारस्य वर्तमानवाचकत्वम् अङ्गीकर्तव्यम् उत द्योतकत्वम् अङ्गीकर्तव्यम् इति प्रश्ने पक्षद्वयस्यापि साधिकाः युक्तयः वर्तन्ते। लट्लकारस्तावत् वर्तमानार्थस्य द्योतक एव न तु वाचकः इति कथयतां मतं प्रथमम् उपपादयामि। तत्र लट्लकारः द्योतकः, को द्योतको नाम कः, प्रथमं द्योतकत्वं नाम किम् इति भवता ज्ञातव्यम्। द्योतकत्वं नाम स्वसमभिव्याहृत पदनिष्ठ शक्त्युद्बोधकत्वं हि द्योतकत्वम् इत्युच्यते। एकत्र समन्वयं प्रदर्श्य प्रकृतमागच्छामः। यथा रमा इति स्थले टाप् इति प्रत्ययेन स्त्रीत्वमुच्यते, अथवा तदुदाहरणं कष्टञ्चेत् द्वौ इति शब्दः स्वीक्रियताम्। द्वौ इति शब्दे औ इति प्रत्ययेन द्वित्वं बुध्यते, द्वित्वं बोध्यते। द्वि इति प्रकृत्यापि द्वित्वमेव बोध्यते। तर्हि प्रकृत्यापि द्वित्वं बोध्यते चेत् औ इति प्रत्ययः किं करिष्यति इत्युक्ते औ इति प्रत्ययः प्रकृत्यर्थ अर्थात् द्वि इति शब्दगत द्वित्वरूपार्थे या शक्तिः वर्तते, द्वि इति शब्दस्य द्वित्वरूपार्थे या शक्तिः वर्तते तां शक्तिम् औ इति प्रत्ययः उद्बोधयति। तुल्यया रीत्या रमा इत्यत्रापि पश्यन्तु, रमा इति शब्दस्य स्त्रीत्वरूपशक्तिः या वर्तते तां शक्तिं टाप् इति प्रत्ययः उद्बोधयति, न तु वाचयति। तस्मात् टाप् प्रत्ययः तत्र द्योतकः, द्वौ इत्यत्र औ प्रत्ययः द्योतकः इत्युच्यते। तुल्यया रीत्या प्रकृतेऽपि वर्तमानस्य लट् द्योतको नाम पच् इति धातोरेव वर्तमानः अर्थः, किन्तु पच धातौ वर्तमानार्थे विद्यमानां शक्तिम् अयं लट्लकारः उद्बोधयति, द्योतयति तावदेव। कुतः एवं द्योतकत्वपक्षः स्वीकर्तव्यः इति चेत् लः कर्मणि च भावे च कर्मकेभ्यः इति सूत्रेण लकारमात्रस्य कर्तार्थः कर्म च अर्थः इति प्रतिज्ञातं वर्तते स्वयं सूत्रकृता। वर्तमाने लट् इति सूत्रेण तावत् ठकारानुबन्धविशिष्टस्य लकारविशेषस्य वर्तमानः अर्थः इति प्रतिज्ञातं सूत्रकृता। एवञ्च किमायातं लः कर्मणि च भावे च कर्मकेभ्यः इति सूत्रं सामान्यमित्यायातं, वर्तमाने लट् इति सूत्रं विशेषः इत्यायातं। सामान्यविशेषयोः बाध्यबाधकभावः शास्त्रे दृष्टः। यथा आद्गुणः वृद्धिरेचि, आद्गुण इति शास्त्रम् अत्सामान्ये परे विधीयते, आद्गुण इति शास्त्रम् अत्सामान्ये परे प्रवर्तते। वृद्धिरेचि इति सूत्रम् अज्विशेषे एज्वर्णे परे एव प्रवर्तते। तस्मात् सामान्यशास्त्रम् आद्गुणः इति
वृद्धिरेचीति सूत्रेण बाधितमिति तयोर्मध्ये बाध्यबाधकभावः शास्त्रे अनुभूतः भवता ज्ञातश्च। तद्वत् प्रकृतेऽपि वर्तमाने लट् इत्यस्य लःकर्मणि च भावे च आकर्मिकेभ्यः इति सूत्रयोः सामान्यविशेषभावे अवगप्ते सति विशेषेण सामान्यशास्त्रं बाधितं भवति। तदा पचतीत्युक्ते विशेषविहितेन वर्तमाने लटिति सूत्रेण लःकर्मणि च भावे च आकर्मकेभ्यः इति सूत्रं बाधितं चेत् तर्हि पचतीति प्रयोगे केवलं वर्तमानार्थमात्रं प्रतीयेत, कर्तृकर्मादिकं न प्रतीयेत इत्यापत्तिः स्यात्। तस्मात् लकारस्य वर्तमानः न अर्थः अपि तु धातोरेवायमर्थः, लट्लकारस्तु केवलं द्योतयति तावन्मात्रम् इति द्योतकत्वपक्षः स्वीक्रियते। सम्यगस्ति, द्योतकत्वमेव स्वीकर्तव्यं तर्हि इति चेत् वाचकत्वमिति पक्षेऽपि युक्तयः वर्तन्ते। कथं वाचकत्वपक्षे युक्तयः पश्यामः। अयम् अस्य अर्थस्य वाचकः इति निर्णेयश्चेत् अन्वयव्यतिरेकौ कारणौ। यथा गौरिति शब्दप्रयोगे गोत्वविशिष्टस्य प्रतीतिः, गौरिति शब्दप्रयोगाभावे गोत्वविशिष्टस्य अप्रतीतिः इति कृत्वा गोशब्दः गोत्वविशिष्टस्य वाचकः इति भवता निर्णीयते। तद्वत् प्रकृतेऽपि पचतीति लट्प्रयोगे सति वर्तमानार्थप्रतीतिः, पचतीति लट्प्रयोगाभावे वर्तमानार्थः न प्रतीयते इति अन्वयव्यतिरेकाभ्यां लट्लकारस्य वर्तमानार्थः वाच्यार्थ एव, वर्तमानस्य लट्लकारः वाचक एव इत्येव निर्णेतव्यम्। अयो तर्हि इदानीमेव खलु उक्तं द्योतकत्वस्वीकारे कर्तृकर्म लःकर्मणि च भावे च कर्मकेभ्यः इति सूत्रस्य वर्तमाने लटिति सूत्रस्य च सामान्यविशेषाभावस्य तथा सति उभयोर्मध्ये बाध्यबाधकभावोऽपि स्यात् इति चेत् वाचकत्वपक्षं स्वीकुर्वतां मते सः दोषः परिह्रियते। कथं परिह्रियते इत्युक्ते यदि लट्लकारः एकेनैव रूपेण उभयार्थबोधकः स्यात् तदा भवदुक्तदोषः स्यात्। किन्तु लःकर्मणि च भावे च कर्मकेभ्यः इति सूत्रे लत्वरूपसामान्यधर्मेण दशसु लकारेषु विद्यमानेन लत्वरूपसामान्यधर्मेण कर्तृकर्मार्थकत्वं प्रतिज्ञातं। वर्तमाने लटिति विशेषसूत्रे तावत् लट्त्वरूपविशेषधर्मेण लट्लकारस्य वर्तमानार्थकत्वं प्रतिज्ञातम्। एवञ्च एकस्यैव लकारस्य शक्ततावच्छेदकभेदो वर्तते। शक्ततावच्छेदकभेदो नाम लकारस्य वर्तमानार्थकत्वं लट्त्वेन रूपेण, कर्तृकर्मार्थकत्वं लत्वेन रूपेण इति कृत्वा उभयोः भेदः वर्तते। तस्मात् बाध्यबाधकभावो नास्ति इति कृत्वा सः दोषः इत्थं परिह्रियते। तस्मात् वाचकत्वं वा स्वीक्रियतां द्योतकत्वं वा स्वीक्रियतां यथा कथञ्चिदपि सङ्गमयितुं शक्यते इति ग्रन्थकृताम् अभिप्रायः। एवं छात्राः एतावता पाठेन लट्लकारमधिकृत्य ग्रन्थे भूषणसारे यावन्तौ विचाराः उपस्थापिताः ते सर्वे अत्र मया पाठिताः। मन्ये भवद्भिः सर्वैः अयं गृहीत इत्येव, अयं सर्वोऽपि विचारः गृहीत इत्येव मन्ये। इतः परं यथा मया पाठस्य आरम्भे एव प्रतिज्ञातम्, अद्यतनपाठे लट्लकारं लिट्लकारञ्च निरूपयामि, लिडर्थञ्च अधिकृत्य पाठयामि इति। एतावता तु लडर्थनिरूपणं तु समाप्तम्। इतः परं लिडर्थमधिकृत्य किञ्चित् पाठयामि। इदानीं लिडर्थमधिकृत्य किञ्चित् पाठयामि। पूर्वोक्तवत् वर्तमान लट् इत्यत्र लट्लकारस्य वर्तमानार्थकत्वे किं प्रमाणम् इति प्रदर्शितं। तद्वत् लटो वर्तमानार्थकत्वे वर्तमाने लटिति सूत्रं यथा प्रमाणं तथैव लिटोर्थनिर्णये
परोक्षे लिट् इति सूत्रमेव प्रमाणम्। तेनैव सूत्रेण लिटोर्थः कः इति ज्ञातुं शक्यते। तथा हि तत्र सूत्रे भूते इति सूत्रमधिक्रियते। अनद्यतने लङ् इत्यस्मात् सूत्रात् अनद्यतने इति पदञ्च अनुवर्तते। एवञ्च अनद्यतनभूते विद्यमाना या परोक्षा क्रिया तद्वाचकात् धातोः लिट् स्यात् इति सूत्रार्थः। तस्मात् सूत्रात् अनद्यतनभूतत्वं परोक्षत्वञ्च लिटोर्थ इति सिद्धम्। तत्र भूतत्वं नाम किम् इति लडर्थनिरूपणसन्दर्भे एव प्रसङ्गवशात् ज्ञातं भवता। इदानीम् अनद्यतनत्वं परोक्षत्वं नाम किमिति ज्ञातव्यम्। एतदुभये ज्ञाते सति परोक्षे लिट् इति सम्पूर्णस्य सूत्रस्य अर्थः ज्ञातुं शक्यते। तत्रापि अनद्यतनत्वं नाम किमिति तु प्रायशः भवद्भिः ज्ञायते एव, अतः विस्तरेण तत्तु नाहं प्रतिपादयितुं गच्छामि। किन्तु किन्नाम परोक्षत्वम् इति संक्षेपेण प्रतिपादयामि। परोक्षत्वं नाम प्रत्यक्षभिन्नत्वं। साक्षात् करोमि इति प्रतीत्यविषयत्वं। घटः मया साक्षात् कृतश्चेत्, प्रत्यक्षीकृतश्चेत् घटः साक्षात् करोमि इति प्रतीतेः विषयः भवति। यदि तादृशप्रतीतो विषयो न भवति चेत् तर्हि सः परोक्षः इत्युच्यते। एवञ्च या क्रिया परोक्षा भवति, साक्षात् करोमि इति प्रतीति विषयो न भवति, तद्वाचकात् धातोः लिट् लकारः प्रयोक्तव्यः। यथा उदाहरणं, यदि ह्यः कश्चन पाकक्रियां निर्वर्तयति, सा च क्रिया मया न दृष्टा, मया न साक्षात्कृता चेत् तर्हि सा पाकक्रिया परोक्षा भवति इति कृत्वा तादृशपरोक्षक्रियावाचकाब्धातोः लिट् प्रयोगो भवति। तदा अहम् अयं पपाच इति प्रयोक्तुं शक्नोमि। तादृशेष्वेव स्थलेषु लिडर्थः सङ्गच्छते, तादृशेष्वेव स्थलेषु लिट् लकारः प्रयोक्तव्यश्च। तत्र ग्रन्थकृता अन्यः कश्चन विचारः उपस्थापितः। यद्यपि इतोपि केचन अंशाः तत्र उपस्थापिताः वर्तन्ते, किन्तु मुख्यम् अंशं तत्र प्रतिपाद्य अद्यतनं पाठं समापयामि। परोक्षे लिट् इति सूत्रे परोक्ष इति पदं किमर्थम्? सुलभं समाधानं। यदि क्रिया प्रत्यक्षा भवति चेत् तत्र लिट् मास्तु इत्येतदर्थम् इति भवता वक्तव्यं। किन्तु सर्वापि क्रिया परोक्षैवेति सिद्धान्तः। यतोहि पाकक्रिया नाम पूर्वमेव उक्तं चुल्युपरिधारणप्रभृति चुल्यधस्थापनपर्यन्तमिति। तत्र चुल्युपरिधारणप्रभृति अधस्थापनपर्यन्तं बहवः अवयवाः वर्तन्ते। तर्हि अवयवानां समूह एव पाकक्रिया इत्युच्यते। अवयवानाम् आशुतरविनाशित्वात् अवयव प्रत्यक्षत्वे संभवे सत्यपि अवयवसमूहरूपक्रिया तावद् अप्रत्यक्षेवेति सिद्धान्तः। एवञ्चेत् सर्वापि क्रिया यदा परोक्षैव अस्ति तर्हि किं व्यावर्तनाय परोक्षवाचकात् धातोः लिट् इति परोक्षेति विशेषणं कृतम् इति प्रश्नः अवश्यम् उदेत्येव। तत्र समाधीयते, यद्यपि अवयवसमूहरूपक्रियायास्तावत् परोक्षत्वम् इष्टमेव, किन्तु अवयवानां तु प्रत्यक्षत्वम् अस्त्येव। तस्मात् यत्र अवयवानामपि प्रत्यक्षत्वं नास्ति, अवयवानामपि परोक्षत्वमेव वर्तते, तत्र लिट् लकारः प्रयोक्तव्यः। यत्र अवयवानां तु प्रत्यक्षत्वं वर्तते तत्र तावत् लिट् लकारः न प्रयोक्तव्यः इति व्यावर्तयितुं तत्र परोक्षेति पदं सार्थकं स्यात्। अतएव अवयवानां प्रत्यक्षत्वस्वीकारादेव, समूहस्य अप्रत्यक्षत्वेपि अवयवानां प्रत्यक्षत्वस्वीकारादेव पश्य मृगो धावति इत्यादि प्रसिद्धाः प्रयोगाः सङ्गच्छन्ते। स च प्रयोगः मृगं पश्येत्यभिप्रायेण न प्रयुक्तः, किन्तु पश्य मृगो धावति, मृगकर्तृकं धावनं पश्य इति धावनं पश्येत्यभिप्रायेण प्रयुक्तः।
यदि समूहस्य प्रत्यक्षत्वात् सर्वदा तस्य क्रियायाः कर्मत्वेन अन्वयो न सम्भवति इत्याक्षेपः स्यात् तर्हि धावनं पश्येत्यभिप्रायेण पश्यमृगो धावति इति प्रयोगो वा कथं सङ्गच्छेत। तस्मात् तत्रापि समूहस्य प्रत्यक्षत्वं चेदपि अवयवानां प्रत्यक्षत्वमादाय एव धावति पश्य इति प्रयोगोऽपि उपपादनीयः। प्रियछात्राः, लिडर्थे इतोप्यन्येप्यंशाः वर्तन्ते, किन्तु समयराहित्यात् अत्रैव अहम् अद्यतनं पाठनं विरमामि। अन्ये ये अंशाः लिडर्थनिरूपणे ग्रन्थे उपस्थापिताः ते अंशाः सर्वेपि ई-टेक्स्ट् मध्ये उपलभ्यन्ते। ततः छात्रैः अवश्यं ज्ञातव्यम् इति उद्बोध्य अद्यतनं पाठम् अत्र समापयामि। धन्यवादः।